श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पदानः शृण्वन्नोतिभिस्सेदसादनम् प्रणो देवे सरस्वते वाचभिर्वाजिनीवते धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दुष्टवागंसस्तनूभिः पश्येम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं नवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः मां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरोम् पूर्वमुच्चार्य वर्णाधीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपम् आधः सन्धानम् संहिता सन्धिः तैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं भूषगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलब्धाङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारिणमच्युतम् आविर्भूतं च षष्ठ्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ हर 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 ॐ
नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शुभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कौल्याय च नमः पार्याय च वार्ष्याय च नमः प्रथरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः शष्प्याय च फेन्याय च नमः शिखत्याय च प्रवाख्याय च ओं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ओं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ओं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे बद्धं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे मगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रेयं च मे लयश्च मृतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवादश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सोषा च मे सुधिनं च मे ॐ शान्ति शान्ति शान्तिः श्री गुरुभ्यो नमः हरिः ओम् यदक्षरपदभ्रष्टं मात्राहीनं दयद्भवेत् तत्सर्वं संविधां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च योनानि चातिरिक्तानि समस्तसाईश्वरा अपराधसहस्राणि क्रियन्ते हर्निशम्भयः दासोऽयमिति मा मत्वा समस्तसाईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसाईश्वरः हरिः ओं दत्तत्रीसाईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम् लंबोदरा गणनाथ गजानन लंबोदरा गणनाथ गजानन लंबोदरा गणनाथ गजानन लंबोदरा गणनाथ गजानन पार्वती नंदन पार्वती नंदन शुभानना पार्वती नंदन शुभानना पार्वती नंदन शुभानना पशुपति तनया विनायक पशुपति तनया पशुपति तनया सिद्धि विनायक प्रणवाकारा शंभो नंदन प्रणवाकारा शंभो नंदन भक्तिपुरीता पाहि गजानन भक्तिपुरीता पाहि गजानन पार्वती नंदन शुभानना पार्वती नंदन शुभानना पार्वती नंदन शुभानना पार्वती नंदन शुभानना लंबोदरा गणनाथ गजानन लंबोदरा पार्वती नंदन शुभानना
పార్వతి నందన పార్వతి నందన లంబోదరా గణనాథ గజానన గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర బాబా మేరే బాబా మాతా పితా గురు సాయి గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర బాబా మేరే బాబా మాతా పితా గురు సాయి గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర ఓం శివ శివ ఓం శివ హరి ఓం శివ శివ ఓం శివ హరి ఓం ఓం శివ శివ ఓం శివ హరి ఓం जय संतोषी माँ जय जय साई माँ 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 मंगल करनी माँ साई संकट करनी मंगल करनी माँ साई संकट हरनी माँ
जानकी वल्लभ जय जय राम, लक्ष्मण सेवित लावण्य राम, रावण मर्दन रणधीर राम, अयोध्यवासी राजा राम, जनप्रिय सुत आत्माभिराम, जनप्रिय सुत आत्माभिराम,
సాయి రామ సాయి రామ. కృష్ణ రామ గోవింద కృష్ణ రామ గోవింద గోకుల నందన గోపాల. కృష్ణ రామ గోవింద గోకుల నందన గోపాల. రామ కృష్ణ గోవింద జై బృందావన గోపాల. చంద్రశేఖర శంభో వందివాహన శంభో. చంద్రశేఖర శంభో వందివాహన శంభో. భవాని శంకర ఓంకారణ ప్రియ దేవా. సాయి ఓంకారణ ప్రియ దేవా. సాయి ఓంకారణ ప్రియ దేవా. శంభో వందివాహన శంభో. దర్శన సుందర రతన నటేశ్వర సుందర రతన నటేశ్వర విభూషిత భవాని శంకర ఓంకారణ ప్రియ దేవా. చంద్రశేఖర శంభో నందివాహన శంభో. నారాయణ హరి నారాయణ హరి నారాయణ వేద పారాయణ. నారాయణ హరి నారాయణ
సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు సమస్తలోకా సుఖినో భవంతు शांति शांति जय बोलो भगवान श्री सत्य साई बाबा जी की।